अथ शततमं दशकम् अग्रे पश्यामि तेजोनिबिडतरकलायावलीलोभीयं पीयूषा प्लावितोऽहं तदनु तदुदरे दिव्यकैशोरवेषं तारुण्यारम्भरम्यम् परमसुखरसास्वादरोमाञ्चिताङ्गैः आवीतं नारदाद्यैर्विलसदुपनिषत्सुन्दरी मण्डलैश्च नीलाभं कुञ्चिताग्रं घनमलतरं संयतं चारुभङ्ग्या रत्नोत्तं साभिरामम् वलयितमुदयच्चन्द्रकैः पिञ्छजालैः मन्दारस्रङ्निवीतं तव पृथुकबरीभारमालोकयेऽहं स्निग्धश्वेतोर्ध्वपुण्ड्रामपि च सुललितां फालबालेन्दुवीथे हृद्यं पूर्णानुकम्पार्णवमृदुलहरी चञ्चलभ्रूविलासैः आनीलस्निग्धपक्ष्मावलिपरिलसितं नेत्रयुग्मं विभोते। ते सान्द्रच्छायं विशालारुणकमलदलाकारमामुग्धतारं कारुण्यालोकलीलाशिशिरितभुवनं क्षिप्यता मय्यनाथे उत्तुङ्गोल्लासिनासम् हरिमणिमुकुरप्रोल्लसद्गण्डपाली व्यालोलत्कर्णपाशाचितमकरमणिकुण्डलद्वन्द्वदिप्रम् उन्मीलद्दन्तपङ्क्तिस्फुरदरुणतरच्छाय बिम्बाधरान्तः प्रीतिप्रस्यन्ति मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृताशोणवाणिप्रवालेनोपातां वेणुनालीम् प्रसृतनखमयूखाङ्गुली सङ्गशारा कृत्वा वक्त्रविन्दे सुमधुरविकसद्रागमुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीथी उत्सर्पत्कंस्तु भश्रीततिभिररुणितं कोमलं कण्ठदेशम् वक्षश्रीवत्सरम्यं तरलतरसमुद्दिप्रहारप्रतानं नानावर्णप्रसूनावलिके वन्यमाला विलोलल्लोलम्बां लम्बमानामुरसितव लंबा तथा भावये रत्नमाला अङ्गे पञ्चाङ्गरागैरतिशयविकसत्सौरभाकृष्टलोकं लीनाने कत्रिलोकी विततिमपि कृशां बिभ्रतं मध्यवल्ली शक्राश्वन्यस्ततप्तोज्ज्वलकनकनिभं पीतचेलं दधानं ध्यायामो दीप्तरश्मिस्फुटमणिरशनाकिङ्किणी मण्डितं त्वा ऊरू चारुतवोरू घनमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभं विशङ्क्य ध्रुवमनिशमुभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्तान्यसनधृतसमस्तार्थपाली समुद्गच्छायं जानुद्वयं च क्रमपृथुलमनोज्ञे च जङ्घे निषेवे मञ्जीरं मञ्जुनादैरिव पदभजनं श्रेय इत्यालपन्तम् पादाग्रं भ्रान्तिमज्जत्प्रणतजनमनोमन्दरोद्धारकूर्मम् उत्तुङ्गाताम्रराजन्नखरहिमकर ज्ञोत्स्नया चा श्रुताना सन्तापध्वान्त हन्त्रीं ततिमनुकलये मङ्गलामङ्गुलीना योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरम् मुक्तिभाजां निवासः भक्तानां कामवर्षद्युतरुकिसलयं नाथते पादमूलं नित्यं चित्तस्थितं मे पवनपुरपते कृष्णकारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मी अज्ञात्वा ते महत्त्वं यदि हनिगदितं विश्वनाथक्षमेथाः स्तोत्रं चैतत्सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैरिदमिह कुरुतामायुरारोग्यसौख्यं स्फीतं लीलावतारैरिदमिह कुरुतामायुरारोग्यसौख्यम् श्री हरये नमः